श्रीनारायणकवचं श्रीगणेशाय नमः ॐ नमो नारायणाय अङ्गन्यासः ॐ ॐ नमः पादयोः ॐ नं नमः जानुनोः ॐ ॐ नमः ऊर्वोः ॐ नां नमः उदरे ॐ रां नमः हृदि ॐ यं नमः उरसि ॐ नमः मुखे ओम यम नमः शिरसे करन्यासः ओम ओम नमः दक्षिण तर्जन्यां ओम नम नमः दक्षिण मध्यमायां ओम ओम नमः दक्षिणा ओम भम नमः दक्षिण ओम गम नमः वाम ओम वं नमः वामा ओम तेम नमः वाम मध्यमायां ओम वाम नमः वाम तर्जन्यां ओम सुम नमः दक्षिणांगुष्ठोर्ध्व परमणी ओम देम् नमः दक्षिणांगुष्ठाय परमणी ओम वाम नमः वामांगुष्ठोर्ध्व परमणी ओम यम नमः वामांगुष्ठाय परमणी विष्णु षडक्षरन्यासः ओम ओम नमः हृदये ओम बिम् नमः मूर्धनि ओम सम नमः भृवोर्मध्ये ओम नमः नमः सिखायाम ओम वेम नमः नेत्रयोः ओम नम नमः सर्वसंधिसू ओम महास्त्राय फट प्राच्यं ओम महास्त्राय फट आग्नेयाम् ओम महास्त्राय फट दक्षिणस्यम् ओम महास्त्राय फट नैऋत्ये ओम महास्त्राय फट प्रतिच्यम् ओम महास्त्राय फट वायव्ये ओम महास्त्राय फट उदित्यम् फट ओं महस््रा फट् ईशान्या ओं महस्ा फट् ऊर्ध्वायां ओं महस््रा फट् अधरायां अस्नारायणकवच राजुप्राक्ष सवाहां रिपुसैनिक्रीडन्युव विर्जि त्रिलोक्या बुभुजे वर्म भगवानख्यानारायणात्मक यथा तथा इन शत्रुन ये न गुप्त जयन मृधे श्रीशुक उच वृत पुरोहित स्वाश्रो महेन्द्रायानुवृक्षते नारायणाख्यम वर्मा तदिहैकमना शृणु विश्व उच धौतांग्रिपाणीराचम्य सपवित्र उदुख कृतश्वांगक्यासो नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायैति विपर्ययमथापि वा करन्यासं ततः कुर्याद्वादशाक्षरविद्यया प्रणवादियकारान्तामङ्गुल्यङ्गुष्ठपर्वशु न्यसेद्रिदयः ओम कारम विकारम अनुमूढ़धनी सकारम तु भ्रुवर्म अध्यनकारम शिखायादिसेद वेकारम नेत्रयोर्युन्जान नकारम सर्वसंधिशु मकारम अस्त्रम उद्दिष्या मंत्रम औरतिरभवेद बुधा शभिसर्गम विष्णुवे नमः इति आत्मानं परमं ध्याये ध्येयम् विद्या तेजस्तपो मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मपतगेन्द्रपृष्ठे दरारि चरमासि गदेषु चापपासान्दधानोष्ट वरुणस्य पाशात् स्थले सुमाया वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादि सुप्रभुः पाया नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्न्यपतञ्च रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयो नीतधरो रामोद्रिकूटे रामो द्रिकूटे स्वथभिप्रवासे सलक्ष्मणो व्याध्वरताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् द्रयः शीर्ष मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान्पात्वपथ्यात् द्वन्द्वाद्वयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात्क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किहि कलेह कालमलात्प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरब्यात् गोविन्द आसङ्गभमात्त वेणुः नारायणः प्राह्ण उदत्तशक्तिर्मध्यन्दिने विष्णुरीन्द्रपाणिः देवोपरान्ने मधुहोग्रधन्वा सायं त्रिधाम आवतु माधवो माम् दोसे हृषिकेश उतार्ध रात्रि निसीत एको वतु पद्मनाभः श्रीवत्स धाम पर रात्रि ईशः प्रत्युष ईसो दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वा तसखो गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिन्धि निष्पिन्भ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् या त्वं यातु धनप्रमथप्रेतमात्रे पिशा च विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावय कृष्णपूरितो भीष्मस्वनो रेर्हृदयानि कम्पयन् त्वं तिग्मधाराशिवरारिसैन्य मीशप्रयुक्तो मम चिन्धि छिन्धि चक्षुंषि चर्मतचन्द्र चादय द्विषा मघोनां यन्योभयम् ग्रहेभ्यो भूत केतुभ्यो नृभ्य एवच शरीरृपेभ्यो दृष्टिभ्यो भूतेभ्यो होभ्य एवच सरमाण्डेतानि भगवन नाम रूपास्त्र कीर्तनात् प्रयान्तु संक्षयम् सद्यो येना श्रेयः प्रदीपकाः गुरुणो भगवान् स्तोत्रस्य स्तोभश्चन्दो मयः रक्षत्वसे सकृच्छ्रेभ्यो विश्वक्षेनह स्वनामभिः सर्वापद्यो हरेण नाम रूपयाना युधानियः बुद्धिन्द्रिय मनः प्राणान् पान्तु पारसदभूषणाः यथा हि भगवानेव वस्तुतः सदसत्ययत् सत्येन अनेनह सर्वे यान्तु नाशमुपद्रवाः यथा विकल्परहितः स्वयं भूषणायुधलिंगाख्या धत्ते शक्तिहिश्वमायया ते नैव सत्यमानेना सर्वग्योभगवान् हरि हि पातु सर्वैः सरूपायरना सदा सर्वत्र सर्वगहा वेदेक्षु देक्षुर्धवमधः समंता प्रहापयन् प्राहापयन्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य स्यञ्जसा येन दंसितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पद व संस्पृशे सद्य साधात्च्य न कुत भय तस्द राजदस्युग्रहादिभ्यो भवदस्युग्रहादिभ्यो व्याघ्रदिभ्यकर्चित इमं पुरा कश्चि कौशिको धारय योगधारण स्वांगं जहौषा तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौचित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत्सद्यः सविमानो ह्यवाक्षिराः सबालखिल्यवचना दस्थे न्यादाय विस्मतः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्री सुखौवाच यइदं या श्रेणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपां छतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जेत्य मृधेसुरान् राजोवाच यया गुप्ता सहस्राक्ष सवाहन ऋपुसैनिक्रीडन्युव विर्जि त्रिलोक्या बुभुजे श्रिय यथा यहाय नून्येन गुप्त जयन्मृधे श्रीशुक उच वृतरोतस्ताश्रो महेंद्रायापृते नारायणाख्यम वर्मा तदीकमना शृणु वैश्वरूपौ वाचा धौतांगृपाणि राजम्य सपवित्र उदंगमुखः कृतस्वांगकरन्यासो मन्त्राभ्यां वाज्ञतः सुचिः नारायणमयम्र्म आगते पादयोर्जानुनो रुर्वो मुखे शिरस्य अनुपूर्व्या धोंकाराधि ॐ नमो नारायणायैति विपर्ययमथापि वा करन्यासं ततः कुर्याद्वादशाक्षरविद्यया प्रणवादियकारान्तामङ्गुल्यङ्गुष्ठपर्वशु न्यसेधृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्येणकारं शिखया दिशेत् नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रुद्दिश्य मंत्रूर्तिर्भव बुध शर्ग फणंतर्विक्षुन ओं विष्णे नमी आत्म परम ध्याद्येय षक्तिद्या तेजस्तपो मूर्तिम मंत्रुदा हेत्त ओं ओम मम सर्वक्षा न्यस्ताङ्घ्रिपद्मपतगेन्द्रपृष्ठे दरारि चरमासि गदेषु चापपाशान्दधानोष्ट गुणोष्ट बाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादोगणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादि सुप्रभुः पाया नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्न्यपतञ्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयो नीतधरो रामो द्रिकूटे स्वथभिप्रवासे सलक्ष्मणो व्याध्वरताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्चहासात् दस्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् द्रयः शीर्षा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात्क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेह धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरब्यात् गोविन्द आशङ्गवमात्त वेणुः नारायणः प्राह्ण उदत्तशक्तिर्मध्यन्दिने देवो देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम् रसी के स उताे एको वतु पद्मनाभ श्रीवत्स धा पर ईश प्रतूष ईशो श्रीधरो जनादन दामोदरो व्यादनुस्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वा तसखो हुता सह निष्पिन्हि निष्पिन्भ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धनप्रमथप्रेतमात्रे पिसा च विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावय कृष्णपूरितो भीष्मस्वनो रेर्हृदयानि कम्पयन् त्वं तिग्मधारासिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मतचन्द्रछादय द्विषा मघोनां हरपाप चक्षुषां यन्योभयं भूत् केुुभ्यो नृभ्य एव चरी सृपेभ्यो भगवन नाम चर्वाणेता भगवन्नामूपस्त्रकीर्तना तो संयम सद्यो ये नेय प्रतीपका गुणो भगवान्त्रोभश्छंदो मभु रक्षेष्रेभ्यो विश्व क्षेणह स्वनामभिः सर्वपाद्यो हरे नाम रूपयाना युधानियः बुद्धिन्द्रिय मनः प्राणान् पान्तु पारसदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेनह सर्वे यान्तु नाशमुपद्रवाः यथैकआत्म्यानुभावानम् बिकल पराहिता स्वयं भूषणा धत्ते सक्ते हिश्शमायया ते नैव सत्यमानेना सर्वब्यो भगवान हरि पातु सर्वैष स्वरूपयरना सदा सर्वत्र सर्वगहा विदेक्षो देक्षोर्धवमधा समंता धनतर्बहिर भगवान नारसिंगहा प्राहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य स्यञ्जसा येन दंसितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः न कुत भय तस्द धारय तो भवदस्युग्रहादिभ्यो व्याघ्रादिभ्यकर्चित इमं पुरा कश्चि कौशिको धारय द्वज योगधधारण या स्वांग जहौषा मरुधन तस्ोपरिम गतिकदा वृतो यत्र दुजक्षयः गगनान््य पतत् सद्यः सविमानो सवालखिल्य सवा लखिल्य वचना दस्थेन यादय प्रास्य प्राची सरस्वतीं स्नात्वा धाम सोमन्वगात् श्रीशुकौ वाचा य या इदं श्रणुयात काले यो चाद्रितः अम नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपां छतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जेत्य मृधेसुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहन रिपुसैनिकन क्रीडन् निवविनर्जत्या त्रिलोक्याभुजे श्रीं भगवस्तन्मख्या हे वर्म नारायणात्मक यथा तथाई नत्रून गुप्त जयन मृधे श्रीशुक उच वृत पुरोहितो महेन्द्रायानुपृक्षते नारायणाख्यम वर्मा तदिहकमना शृणु विश्व उच धौतांग्रिपाणीराचम्य सपित्र उदंगुख कृत स्वांग करन्यासो मन्त्राभ्याम वाज्ञतः सुचिः नारायणमयम्र्म सन्नहेद्ययागते पादयोर्जानुनो रुर्वो रुदरे हृद्यथोरसि मुखे शिरस्य अनुपूर्व्या धोंकारादि नमो नारायणायते विपर्यय मथापिवा करन्यसं ततः कुरुया द्वादसाक्षर प्रणवादी अकाराता मंगुल्यंगुष्ठपर्वशु न्यसेहृद ओंकार विकारमनमूर्धनी सकारं तो भ्रुवो मध्येणकार शिखया दिशे विकार नेत्रुन्यासन्धिशु मकारमस्त्रुद्दिश्य मंत्रूर्तिर्भव श विसर्गम फणंतर्विक्षुनशेद विष्णे नमे आत्मानं परमं ध्यायेध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्म पतगेन्द्रपृष्ठे दरारि चरमासि गदेषु चाप पाशान्दधानोष्ट जले मां रक्षतु गणेभ्यो वरुणस्य पाशात् सुमाया मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादि सुप्रभुः पायान्नृसिंहोऽसुरयूथ पारिः विमुञ्चतो यस्य महाट्टहासम्

नारायणः पातु नरश्चासात् दस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् द्रयः शीर्षा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्वयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात् क्रोधवसादहीन्द्रः द्वे भगवान् प्रबोधात् बुद्धस्तुपाखंडगणप्रमादात्, कल्किः कलेह कालमलात्प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया गोविन्द आसङ्गमात्त नारायणः प्राह्ण उदात्त मध्यं दिने विष्णु ररेंद्र मधुहोग्रधन्वा सायं त्रिधाम आवतु माधवो माम् दोषे रसी केस उतार्ध रात्रि एको वतु पद्मनाभः श्री वत्सधाम प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदग्ध्यरिसैन्यमाशु कक्षं यथा वा तसखो हुता सह गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिन्धि कूष्माण्डवैनायकयक्षरक्षो चूर्णयारीन् या त्वं यातु धनप्रमथप्रेतमात्रे पिशा च विप्रग्रहघोरदृष्टीन् धरेन्द्रविद्रावय कृष्णपूरितो भीष्मस्वनो रेर्हृदयानि कम्पयन् त्वं तिग्मधाराशिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मतचन्द्रछादय द्विषाघोना हर पाप पापच्क्षुषा भूत केतुभ्यो नृभ्य सरिशृपेभ्यो दृष्टिभ्यो भूतेभ्योहोभ्यव सर्वाणता भगवन्नामूपास्त्रकर्तना प्रयान्तु संयम सद्यो ये नेय प्रतीपका गरुणो भगवान स्तोत्रस स्तोभश्चन्दो मयः प्रभुः रक्षत्वशेषकृक्षेभ्यो विश्वक्षेनह स्वनामभिः सर्वापद्यो हरे नाम रूपयाना युधानियः बुद्धिन्द्रिय मनः प्राणान् पान्तु पारसदभूषणाः यथा हि भगवानेव वस्तुतः सदसत्ययत् सत्यनाने न ननेन ननह सर्वे यांतो नाशमुपद्रवाः यथैकआत्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्घाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नह सदा सर्वत्र सर्वगः वि देख्चु समन्ता दीक्षूर्ध्वमधः समन्था दन्तर्बर्हिर्भगवान्नारसिंहः प्रापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य स्यञ्जसा येन दंसितो सुरयूथपान् एतद्धारयमानस्तु यम यम पश्यति चक्षुषा पदावा व संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद् तस्य विद्यां धारयतो भवेत् राजदस्य उग्रहादिभ्यो व्याघ्रादिभ्यश्च कहर्चित इमं विद्यां पुरा कश्चित् कौशिको धारयन् योगधारणया स्वाङ्गं जहौषा मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः स विस्मतः प्रास्य प्राची सरस्वत्याम् स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य या इदं श्रृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपां च तक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विर्जिमृधेशुराजोवाच यया गुप्ता सहस्राक्ष सवाहन रिपुसैनिक्रीड्निव विर्जि त्रिलोक्या बुभुजे श्रिय भगवस्तन्म्माख्यायत्मक यहाय नून्यन गुप्त जयन्मृधे श्रीशुक उच वृतः पुरोहितस्त्वाश्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्यासपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिश्पूवीन विसेद ओं नमो नारायणाएती विपर्यथा करनयास तत कुदाक्षर विद्य प्रणवादीयकाराता मंगुल्यंगुष्ठपर्वशु न्यसें हृदय ओंकार विकारमनमूर्धनी सकारं तो भ्रुवो मध्यम शिखया वेकारम नेत्रयोर् युञ्जान नकारम सर्वसंधिसो मकारम अस्त्रमुद्दिश्य मंत्रमूर्तिर् भवेद् बुधः शवि सर्गं फणंतं तत् सर्व दिक्षु बिनिरदिसेत ओम विश्ववे नमः इते आत्मनम परमं ध्यायेध्येयं षटशक्तिभिर विद्या तेजस्तपो मूर्तिमिमं ओम हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्म पतगेन्द्रपृष्ठे दरारि चरमासि गदेषु चापपासान्दधानोष्ट गुणोष्ट बाहुः जलेषु मां रक्षतु गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादि सुप्रभुः पायान्नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्न्यपतश्च गर्भाः

पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् द्रयः शीर्षा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्व द्वन्द्वाद्वयादृशभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात्क्रोधवसादीन्द्रः द्वे द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेह कालमलात्प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरब्यात् गोविन्द आसङ्गभमात्त वेणुः नारायणः प्राह्ण उदत्तशक्तिर्मध्यन्दिने विष्णुरीन्द्रपाणिः देवोपराह्णे मधुहोऽग्रधन्वा सायं त्रिधामावतु माधवो माम दोसे हृसी के स उतार्ध रात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तम् दन्दग्धिदग्ध्यरिसैन्यमाशु कक्षं यथा वा तसखो हुता सह। गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिन्धि निष्पिन्भ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चोर्णयचूर्णयारीन् या त्वं यातु धनप्रमथप्रेतमात्रे पिसा च विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावय कृष्णपूरितो भीष्मस्वनो रेर्हृदयानि कम्पयन् त्वं तिग्मधाराशिवरारिसैन्य मीशप्रयुक्तो मम चिन्धि छिन्धि चक्षुंषि चर्मतचन्द्रछादय द्विषा मघोनां हरपाप यन्यो भयंग्रहे भ्यो भूत केतुभ्यो नृभ्य न भ्ये वचा भूतेभ्यो होभ्य दश्त्री भ्यो भूते भ्यो हो भ्ये प्रयान्तु संशयम् सद्यो येना स्रेयह प्रतिपक्का गरुणो भगवान् स्तोत्रस्तो भस्चन्दो मायह प्रभु रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणः स्वनामभिः शर्वापद्यो हरेर्नाम रूपयानायुधानियः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकआत्म्यानुभावानं विकल्परहितः स्वयं भूषणा युधलिङ्घाख्य धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नह सदा सर्वत्र सर्वगः वेदेक्षु दिक्क्षोर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य स्यञ्जसा येन दंसितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पद वह संस्पृशे सद साधात्सुच्य कतचिभ विद्यां राजदस्युग्रहादिभ्यो भवदस्युग्रहादिभ्यो कहर्चित इमं पुरा कश्चि कौशिको धारय योगधारण स्वांगं जहौषा तस्योपरि परिविमानेन गन्धर्वपतिरेकदा ययौचित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत्सद्यः सविमानो ह्यवाक्षिराः स बालखिल्यवचनादस्थे न्यादाय विस्मतः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्री सुखौवाच यइदं या श्रणुयात काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपां छतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जेत्य मृधेसुरान् राजोवाच यया गुप्ता सहस्राक्ष सवाहां रिपुसैनिक्रीडन्युवर्जिता त्रिलोक्या बुभुजे श्रिय यथा यहाय नून्येन गुप्त जयन्मृधे श्रीशुकवाच वृत पुरोतस्वाश्रो महेंद्रायापृक्षते नारायणाख्यम वर्मा तदीकमना शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्या सपवित्रौदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेऽद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ओं नमो नारायणाएती विपर्यथ पिवा करनयास तत कुक्षर विद्य प्रणवादीयकाराता न्यसे न्यसेधिदय ओंकार विकारमनमूर्धनी सकारं तो भ्रुवो मध्ये नकार शिखया दिशे विकार नेत्रुंजा मकारमस्त्रमुद्दस्य मंत्रमूर्तिर्भवेद्बुधः शविसर्गं फणंतं तत् सर्वदिक्छुबिनिर्दिसेत् ओम विश्ववे नमः इते आत्मनम परमं ध्यायेद्येम षटशक्तिभिरयुतम विद्या तेजस्तपोमूर्तिमिमम मंत्रमुदाहरेत ओम हरिरविदध्यान मम सर्वरक्षाम न्यस्ताङ्घ्रि पद्मः पतगेन्द्रपृष्ठे दरारि चरमासि गदेषु चापपासान्दधानोष्ट गुणोष्ट बाहुः जलेषु मां रक्षतु गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादि सुप्रभुः पाया नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विने दुर्न्यपतञ्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयो नीतधरो वराहः रामोद्रिकूटे द्रिकूटे स्वथभिप्रवासे सलक्ष्मणो व्याध्वरताग्रजोऽष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्चहासात् दस्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् द्रयः शीर्षा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्वयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्तात् बलो गणात्क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तुपाखण्डगणप्रमादात् कल्किः कलेह धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरब्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राह्न विष्णुररीन्द्रपाणिः देवो देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम् दोषे ह्रसी के स उताे निशीथको वो पद्मनाभ हैीवत्सा पर ईश प्रत्यूष ईशो सिधरो जनादन दामोदरो व्यादुसध्यम प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वा तसखो हुता सह गदेशनिस्पर्शन निष्पिन्धि निष्पिन्भ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो रक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धनप्रमथप्रेतमात्रे पिसा विप्रग्रहघोरदृष्टिन् कृष्णपूरितो भीष्मस्वनो रेर्हृदयानि कम्पयन् त्वं तिग्मधारासिवरारिसैन्य मीषप्रयुक्तो मम चिन्धि छिन्धि चक्षुंषि चर्मतचन्द्रचादय द्विषा मघोनां हरपाप चक्षुषां यन्योभयं भूत् केतुभ्यो भ्यो न भ्यः एव भूतेभ्यो होभ्य भ्यो दश्त्रिभ्यः भूते भ्यः हो भ्यः एव प्रयान्तु संशयम् सद्यो ये न हश्रेयः प्रतिपक्कः गरुणो भगवान् स्तोत्रस् स्तोभ्यः चंदोमाया प्रभुः रक्षत्वा से विश्वक्षेनः स्वनाम भी शर्वापद्यो हरेर्नाम रूपयाना युधानियः बुद्धेन्द्रिय मनः प्राणान् पान्तु पार्षद भूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्प रहितः स्वयं भूषणायुधलिङ्घाख्य धत्ते शक्तिः समायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नह सदा सर्वत्र सर्वगः वेदेक्षु दिक्चूर्ध्व मदह समन्ता दन्तर्बहिः भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य स्यञ्जसा येन दंसितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात्सभिमुच्यते न कुतिदय तद्यां धारयो राजदस्युग्रहादिभ्यो दसुग्रहादिभ्यो कहर्चित इमं विद्यां पुरा कश्चि कौशिको धारय योगधारण या स्वांगं जहौषा मरुन्वनी तस्ोपर विमेन गंधर्वपति यौचिथ स्त्री वृतो यत्र दुजक्षयः गगनान््य पतत् सद्यः सविमानो सवालखिल्य सवा लखिल्य वचना दस्थेन यादय विस्मतः प्रास्य प्राक्षे सरस्वतीं स्नात्वा धाम स्वमन्वगात् श्री सुखौ य या इदं श्रणुयात काले यो तम भूतानि मुच्यते सर्वतो शर्वो भयाद विद्यामगत विस्वतुलोक्यलक्ष्मींबुभुजे विजिमृरा श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां षे नारायण कथनम् जय जय श्री नारायण अर्पण प्रतिदिन इस स्तोत्र का पाठ श्रवण करने से सभी प्रकार की बाधाएं दूर होती हैं सुख शांति समृद्धि और जीवन में उत्थान प्राप्त होता है आप पाठ अवश्य श्रवण करें यदि चैनल में नए हैं तो चैनल को सब्सक्राइब करें वीडियो शेयर करें लाइक करें